श्रीमते रामानुजाय नमः। श्रीमते निगमान्त महादेशिकाय नमः। श्री पादुका सहस्रम श्रृंगार पत्तदिः दशमी। शौरे श्रृंगार चेष्टानां प्रसूतिं पादुकां भजे। यामेष भुङ्क्ते शुद्धान्तात् पूर्वं पश्चादपि प्रभुः। शौरे श्रृंगार चेष्टानां प्रसूतिं पादुकां भजे। यामेष भुङ्क्ते शुद्धान्तात् पूर्वं पश्चादपि प्रभुः। प्रणत त्रिदशेन्द्रमौलिमाला मकरन्दात्र परागपङ्किलेन अनुलिम्पति पादुके स्वयं त्वाम् अनुरूपेण पदेन रङ्गनाथः। अवदात हिमांशुकानुशक्तं पदरक्षे त्वयि रङ्गिनः कदाचित्। किमपि स्थितमद्वितीयमाल्यं विरलावस्थितमौक्तिकं स्मरामि। असहाय गृहीतग्रङ्गनाथाम् अवरोधाङ्गनसीम्नि पादुके त्वां सुदृशः स्वयमर्चयन्ति दूरात् अवतंसोत्पलवासितैरपाङ्गैः। निर्विश्यमानमपि नूतन सन्निवेशं कैवल्यकल्पित विभूषणकायकान्तिं कालेषु निर्विशसि रङ्गयुवानमेका शृङ्गार नित्यरसिकं मणिपादरक्षे। निद्रायितस्य कमितुर्मणिपादुके त्वं पर्यङ्किका परिसरं प्रतिपद्यमाना। श्वासानिलप्रचलितेन वजस्य भीक्ष्णं नाभिसरोजरजसा नवमङ्गरागम्। शयितवति रजन्यां पादुके रङ्गबन्धौ चरणकमलपार्श्वे सादरं वर्तसे त्वम्। पनिपतिशयनीयात् उत्थितस्य प्रभाते प्रथमनयनपातं पावनं प्राप्तुकामा। चरणकमलसङ्गात् रङ्गनाथस्य नित्यं निगमपरिमलं त्वं पादुके निर्गमन्ति। नियतमतिशयाना वर्तसे सावरोधं हृदयमधिवसन्तीं मालिकां वैजयन्तीम्। उपनिषदबलाभिर्नित्यमुत्तं सन्नीयं किमपि जलधि कन्या हस्त संवाहनार्हम्। तव तु चरणरक्षे देवि लीलारविन्दं चरणसरसिजं तत् चारुचाणूरहन्तुः। अखिलान्तपुरवारेषु अनेकवारं पदावनिस्वैरम् अनुभवति रङ्गनाथ विहार विक्रान्ति सहचरीं भवति। अखिलान्तपुरवारेषु अनेकवारं पदावनिस्वैरम् अनुभवति रङ्गनाथ विहार विक्रान्ति सहचरीं भवति। इति श्री रङ्गनाथ पादुका सहस्रे श्रृंगार पत्तदिः दशमी।